देवी माहात्म्यं दुर्गासप्तशतीसप्तमोध्यायः वधो नाम सप्तमोध्यायः ध्यानम् ध्यायें रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषधासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने తే దృష్టంసమాతు ముద్యమంచుత ఆకృష్ట చాపాసిధరాస్త నే తత్సమీపగా తోపం చకారోచైరంబికా తానరీన్ క్యావదనం మషీవర్ణమూతదా మృక్కుటిలాటఫలకాదృతం కాళీ కరాళవదనా వినిష్క్రాంతసి పాశిని ವಿಚಿತ್ರಧರಾ ನರಮಾ ವಿಭೂಷಣಾ ದ್ವೀಪಿಚರ್ಮ ಪರಿಧಾನ ಶುಷ್ಕ ಮಾಂಸಾತಿಭೈರವಾ ಅತಿವಿಸ್ತರವದನಾ ಜಿಹ್ವಾಲಲನಭೀಷಣ ನಿಮಗ್ನಾರತನಯನಾ ನಪೂರಿತಿಮುಖ ಸಾವೇಗೇನಾ ಪತಿಾತಯಂತೀ ಮಹಾಸುರನ್ ಸೈನ್ಯ ತತ್ರ ಸುರಾರೀನಾಮಭಕ್ಷಯತ ತದ್ಬಲಂ पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् ततैव योधं रथं सारथिना सहा निक्षिप्य वक्त्रे दशनैश्चर्वयत्यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् गैर मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेना जग्राहृषा दर्शनेर्मत्तितान्यपि बलिनाम तद्बलं सर्वमसुराणां दुरात्मनां ममर्दाभक्षयच्चा नान्यन्यं चा, चा तथा असिना निहत्ताकेचित् केचित् खट्वांगा ताडिता जगमुर्विनाशमसुरा दन्ताग्राभिः क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डो चण्डोभिदुद्राव तां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो सातिरुषा भीमं भैरवनादिनी काली कराळवदना दुर्दर्शदशनोज्ज्वला उक्ताय च महासिंहम् देवी चण्डमधावता गृहीत्वा केशेषु शिरस्तेनासि नाचिन अथ मुण्डोऽव्यधावताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपात यद्मौ सा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो वेजे भयातुरम् शिरश्चण्डस्य काळी च गृहीत्वा मुण्डमेव च प्राहप्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् मया तवा त्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ఋషిరువాచ తావానీత తో దృష్ట ముండ మహాసుర ఉచ కాళీం కళ్యాణీ లలిత చండికాచయస్మాండం చ ముండం చూహీ త్వపాగత చాముండేతి తోకే ఖ్యాతీ భవిష్యసి ீ மாேேயபுராணே சாவர்ணிக்கே மன்வந்தே தேவிமாத்மேச்சண்டோ நாம சப்தமாம்பூர்ணம்